श्री विष्णु पूजा स्तोत्र। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्मविष्णुं मायापुरे हृदयपङ्कजसन्निविष्टं श्रद्धानदी विमलचित्तजलाभिषिक्तं नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिषान्तं सर्वलोकान्तरस्थं ओंकारारव्यं योगिहृद्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि। कलपद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युत प्रभो गहाणलक्ष्मी धरणी समन्वितं पादोदकं ते परिकल्पयामि। पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाण लक्ष्मी धरणी समन्विता। ब्रह्मेन्द्र रुद्राग्निमुनीन्द्र सेव्या पादारविन्दामुद सन्निभाङ्गम् अर्ध्यं गृहाणाश्रित पारिजातं श्रिया साम्भोजदलायताक्षं तीर्थोदकं गाङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दद्याज्ययुक्तं मधुपर्कसंज्ञं गृहाण देवेश यथा क्रमेण। आकल्प संशोभित दिव्यगात्र राकेन्द्रुनीकाशमुखारविन्द दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकः काञ्चन कुम्भसस्थे सुवासितैर्देवं सुमन्त्रपूते मायार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठोतनदी प्रवाह। मंदाकिनी जहुनुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भो घनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंसृतं कामधेनोः समद्भूतं देवर्षि पितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां। चन्द्रमण्डल सङ्काशं सर्वदेवप्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम्। आज्यं सुराणामाहारमाज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम्। सर्वौषधि समुत्पन्नं पीयोषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वरं। यक्षुदण्ड समुद्भूत दिव्यशरकारया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदर प्रावरणं गृहाण मायाबल प्रावृत दिव्यरूपं सुवर्णतन्तूद्भवयज्ञसूत्रं मुक्ताफलस्योत्तमनेकरत्नं गृहाण तद्व प्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिकाकर्दमचन्दनानि काश्मीरसंयोजितगन्धसारे विलेपनं स्वीकुरु देवदेव श्रीदेवि वक्षो जविलेपनाङ्ग। श्रीगन्धं चन्दनोर्मिश्रं कर्पूरेण सुसंयुतं विलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यताम्। सेवन्तिकावकुलचम्पकपाटलाब्जे पुन्नागजातिकरवीररसालपुष्पे बिल्वप्रवाल तुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मायार्पितानि। त्वं गृह्यतां देववर प्रसीद। केयूर कटके चैव हस्ते चित्रांगुलीयकं माणिक्योल्लासमुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्म्योः आङ्गुलिमुद्रिकाश्चैव गृहाण पुरुषोत्तमं श्रीखण्डलाक्ष्यासितकाष्ठादिव्य कर्पूरकाला गुरुकर्दमानी स्वचोरकाचन्दन देववदारु मानसीनखं शैलपूजितकाश्च काला गुरु प्रचुर गुग्गुल गन्ध धूपेर नानाविधैः सुरभितैः खलु धूप्यमानैः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयि दयां कुरु लोकनाथ। सूर्येन्दुकोटि प्रभ वासुदेव दीपावलिं गोधृतवर्तिकायुक्तां गृहाण लोकत्रय पूजिताङ्घ्रे धर्मप्रदीपान् कुरु दीप्यमानं स्वामिन लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पंचभक्ष सुभोजनं मक्षिकामशकाः केशाः पृथुबीजानि वल्कलाः पाषाणमस्थिकं सर्वं कृमिणी कीट पिपीलिकाः एतान् सवान् परित्यज्य शुचिपाकानि यानि वै तानि सर्वाणि गृह्णीष्व मया दत्तानि माधव। कदलीपनसम्राणां सुपक्वानि फलानि च अन्नं चतुर्विधं सूपं सद्यस्तप्तधृतं दधि मया समर्पितं सर्वं संग्रहाण श्रिया सह। सौवर्णस्थाली मध्ये मणिगणखचिते गोघृताक्तागन सुपक्वान् भक्ष्यान् भोज्याश्च लेह्यान् परिमित महाचोष्यन्नं निधाय नानाशाकैरुपेतं दधि मधु सुगुड क्षीरपानीययुक्तं ताम्बूलं चापि विष्णो प्रतिदिवसमहो मानसे कल्पयामि। सुपोगरवण्डैश्च सुशुभ्रर्णे सुशङ्खचूर्णैर्धनसारमिश्रैः मायार्पितं देव दया समुद्र ताम्बूलमेतत् प्रमुदा गृहाण नीराजनं स्वीकुरु देव देव नीलोत्पलश्रीकर नीरजाक्ष गृहाण देवासुरमौलिरत्न मरीचि नीराजित पाद पद्म पुष्पांजलिं स्वीकुरु पुष्कराज प्रसन्न कल्पद्रुम पारिजात इन्द्रादि वृन्दारक वन्द्यपाद नमोऽस्तु ते देववर प्रसीद। यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिण पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभव त्राहि मां कृपया देव शरणागत वत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष जनार्दन। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहुवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यस्व परमेश्वर। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दनं यत् पूजितं मया देव परिपूर्णं तदस्तु मे। अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमीति मां मत्वा क्षमस्व परमेश्वर। मत्समो नास्ति पापिष्ठः त्वत्समो नास्ति पापः इति संचित्य देवेश यथेच्छसि तथा कुरु। भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं मम। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुख संपत्तिः पुण्याच्च तव दर्शनात्। रूपं देहि जयं देहि यशो देहि द्विषो जहि पुत्रान् देहि धनं देहि सर्वान् कामाश्च देहि मे। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं। विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्मविष्णुं मायापुरे हृदयपङ्कजसन्निविष्टं श्रद्धानदी विमलचित्तजलाभिषिक्तं नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिषान्तं सर्वलोकान्तरस्थम् ओंकारारव्यं योगिहृद्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि। कलपद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युत प्रभो गहाणलक्ष्मी धरणी समन्वितं पादोदकं ते परिकल्पयामि। पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाण लक्ष्मी धरणी समन्विता। ब्रह्मेन्द्र रुद्राग्निमुनीन्द्र सेव्या पादारविन्दामुद सन्निभाङ्गम् अर्ध्यं गृहाणाश्रित पारिजातं श्रिया साम्भोजदलायताक्षं तीर्थोदकं गाङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दद्याज्ययुक्तं मधुपर्कसंज्ञं गृहाण देवेश यथा क्रमेण। आकल्प संशोभित दिव्यगात्र राकेन्द्रुनीकाशमुखारविन्द दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकः काञ्चन कुम्भसस्थे सुवासितैर्देवं सुमन्त्रपूते मायार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठोतनदे प्रवाह। मन्दाकिनी जहुनुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भो घनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंसृतं कामधेनोः समद्भूतं देवर्षि पितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां। चन्द्रमण्डल सङ्काशं सर्वदेवप्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम्। आज्यं सुराणामाहारमाज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम्। सर्वौषधि समुत्पन्नं पीयोषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वरं। यक्षुदण्ड समुद्भूत दिव्यशरकारया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदर प्रावरणं गृहाण मायाबल प्रावृत दिव्यरूपं सुवर्णतन्तूद्भव यज्ञसूत्रं मुक्ताफलस्योत्तमनेकरत्नं गृहाण तद्वप्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिकाकर्दमचन्दनानि काश्मीरसंयोजितगन्धसारे विलेपनं स्वीकुरु देवदेव श्रीदेवि वक्षोजविलेपनाङ्ग। श्रीगन्धं चन्दनोर्मिश्रं कर्पूरेण सुसंयुतं विलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यताम्। सेवन्तिकावकुलचम्पकपाटलाब्जे पुन्नागजातिकरवीररसालपुष्पे बिल्वप्रवाल तुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मायार्पितानि त्वं गृह्यतां देववर प्रसीद। केयूरकटके चैव हस्ते चित्राङ्गुलीयकम्। माणिक्योल्लासमुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्म्योः आङ्गुलिमुद्रिकाश्चैव गृहाण पुरुषोत्तमं श्रीखण्डलाक्ष्यासितकाष्ठादिव्य कर्पूरकाला गुरुकर्दमानी स्वचोरकाचन्दनदेववदारु मांसीनखं शैलपूजितकाश्च काला गुरु प्रचुर गुग्गुलगन्धधूपेर् नानाविधैः सुरभितैः खलु धूप्यमानैः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयि दयां कुरु लोकनाथ। सूर्येन्दुकोटिप्रभवासुदेव दीपावलिं गोधृतवर्तिकायुक्तां गृहाणलोकत्रयपूजिताङ्घ्रे धर्मप्रदीपान् कुरु दीप्यमानं स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष सुभोजनं मक्षिकामशकाः केशाः पृथुबीजानि वल्कलाः पाषाणमस्थिकं सर्वं कृमिणीकीटपिपीलिकाः एतान् सवान् परित्यज्य शुचिपाकानि यानि वै तानि सर्वाणि गृह्णीष्व मया दत्तानि माधव। कदलीपनसम्राणां सुपक्वानि फलानि च अन्नं चतुर्विधं सूपं सद्यस्तप्तधृतं दधि मया समर्पितं सर्वं संग्रहाण श्रिया सह। सौवर्णस्थालिमध्ये मणिगणखचिते गोघृताक्तागन सुपक्वान् भक्ष्यान् भोज्याश्च लेह्यान् परिमित महाचोष्यन्नं निधाय नानाशाकैरुपेतं दधि मधु सुगुड क्षीरपानीययुक्तं ताम्बूलं चापि विष्णो प्रतिदिवसमहो मानसे कल्पयामि। सुपोगरवण्डैश्च सुशुभ्रर्णे सुशङ्खचूर्णैर्धनसारमिश्रैः मायार्पितं देव दया समुद्र ताम्बूलमेतत् प्रमुदाग्रहाण नीराजनं स्वीकुरु देव देव नीलोत्पलश्रीकर नीरजाक्ष गृहाण देवासुरमौलिरत्न मरीचिनीराजितपादपद्म पुष्पाञ्जलिं स्वीकुरु पुष्कराज प्रसन्नकलपद्रुमपारिजात इन्द्रादिवृन्दारकवन्द्यपाद नमोऽस्तु ते देववर प्रसीद। यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिण प्रदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभव त्राहि मां कृपया देव शरणागत वत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष जनार्दन। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहुवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यस्व परमेश्वर। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दनं यत् पूजितं मया देव परिपूर्णं तदस्तु मे। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमीति मां मत्वा क्षमस्व परमेश्वर। मत्समो नास्ति पापिष्ठः त्वत्समो नास्ति पापः इति संचित्य देवेश यथेच्छसि तथा कुरु। भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं मम। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्तिः पुण्याच्च तव दर्शनात्। रूपं देहि जयं देहि यशो देहि द्विषो जहि पुत्रान् देहि धनं देहि सर्वान् कामाश्च देहि मे। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं। लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्मविष्णुं मायापुरे हृदयपङ्कजसन्निविष्टं श्रद्धानदी विमलचित्तजलाभिषिक्तं नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिषान्तं सर्वलोकान्तरस्थं ओङ्कारारव्यं योगिहृद्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि। कलपद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युत प्रभो गहाणलक्ष्मी धरणी समन्वितं पादोदकं ते परिकल्पयामि। पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाण लक्ष्मी धरणी समन्विता। ब्रह्मेन्द्र रुद्राग्निमुनीन्द्र सेव्या पादारविन्दामुद सन्निभाङ्गम् अर्ध्यं गृहाणाश्रित पारिजातं श्रिया साम्भोजदलायताक्षं तीर्थोदकं गाङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दध्याज्ययुक्तं मधुपर्कसंज्ञं गृहाण देवेश यथा क्रमेण। आकल्प संशोभित दिव्यगात्र राकेन्द्रुनीकाशमुखारविन्द दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकः काञ्चन कुम्भसस्थे सुवासितैर्देवं सुमन्त्रपूते मायार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठोतनदी प्रवाह। मन्दाकिनी जहुनुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भो घनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंसृतं कामधेनोः समद्भूतं देवर्षि पितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां। चन्द्रमण्डल सङ्काशं सर्वदेवप्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम्। आज्यं सुराणामाहारमाज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम्। सर्वौषधि समुत्पन्नं पीयोषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वरं। यक्षुदण्ड समुद्भूत दिव्यशरकारया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदर प्रावरणं गृहाण मायाबल प्रावृत दिव्यरूपं सुवर्णतन्तूद्भव यज्ञसूत्रं मुक्ताफलस्योत्तमनेकरत्नं गृहाण तद्वप्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिकाकर्दमचन्दनानि काश्मीरसंयोजितगन्धसारे विलेपनं स्वीकुरु देवदेव श्रीदेवि वक्षोजविलेपनाङ्ग। श्रीगन्धं चन्दनोर्मिश्रं कर्पूरेण सुसंयुतं विलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यताम्। सेवन्तिकावकुलचम्पकपाटलाब्जे पुन्नागजातिकरवीररसालपुष्पे बिल्वप्रवाल तुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मायार्पितानि त्वं गृह्यतां देववर प्रसीद। केयूरकटके चैव हस्ते चित्राङ्गुलीयकं। माणिक्योल्लासिमुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्म्योः आङ्गुलिमुद्रिकाश्चैव गृहाण पुरुषोत्तमं श्रीखण्डलाक्ष्यासितकाष्ठादिव्य कर्पूरकाला गुरुकर्दमानी स्वचोरकाचन्दनदेववदारु मानसीनखं शैलपूजितकाश्च काला गुरुप्रचुरगुग्गुलगन्धधूपेर् नानाविधैः सुरभितैः खलु धूप्यमानैः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयि दयां कुरु लोकनाथ। सूर्येन्दुकोटिप्रभवासुदेव दीपावलिं गोधृतवर्तिकायुक्तां गृहाणलोकत्रयपूजिताङ्घ्रे धर्मप्रदीपान् कुरु दीप्यमानं स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष सुभोजनं मक्षिकामशकाः केशाः पृथुबीजानि वल्कलाः पाषाणमस्थिकं सर्वं कृमिणीकीटपिपीलिकाः एतान् सवान् परित्यज्य शुचिपाकानि यानि वै तानि सर्वाणि गृह्णीष्व मया दत्तानि माधव। कदलीपनसम्राणां सुपक्वानि फलानि च अन्नं चतुर्विधं सूपं सद्यस्तप्तधृतं दधि मया समर्पितं सर्वं संग्रहाण श्रिया सह। सौवर्णस्थालिमध्ये मणिगणखचिते गोघृताक्तागन सुपक्वान् भक्ष्यान् भोज्याश्च लेह्यान् परिमित महाचोष्यन्नं निधाय नानाशाकैरुपेतं दधिमधु सुगुड क्षीरपानीययुक्तं ताम्बूलं चापि विष्णो प्रतिदिवसमहो मानसे कल्पयामि। सुपोगरवण्डैश्च सुशुभ्रर्णे सुशङ्खचूर्णैर्धनसारमिश्रे मायार्पितं देवदया समुद्र ताम्बूलमेतत् प्रमुदाग्रहाण नीराजनं स्वीकुरु देव देव नीलोत्पलश्रीकरनीरजाक्ष गृहाण देवासुरमौलिरत्न मरीचिनीराजितपादपद्म पुष्पाञ्जलिं स्वीकुरु पुष्कराज प्रसन्नकलपद्रुमपारिजात इन्द्रादिवृन्दारकवन्द्यपाद नमोऽस्तु ते देववर प्रसीद। यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिण प्रदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभव त्राहि मां कृपया देव शरणागत वत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष जनार्दन। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहुवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यस्व परमेश्वर। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दनं यत् पूजितं मया देव परिपूर्णं तदस्तु मे। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमीति मां मत्वा क्षमस्व परमेश्वर। मत्समो नास्ति पापिष्ठः त्वत्समो नास्ति पापः इति संचित्य देवेश यथेच्छसि तथा कुरु। भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं मम। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्तिः पुण्याच्च तव दर्शनात्। रूपं देहि जयं देहि यशो देहि द्विषो जहि पुत्रान् देहि धनं देहि सर्वान् कामाश्च देहि मे। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं। लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। आराधयामि मणिसन्निभमात्मविष्णुं मायापुरे हृदयपङ्कजसन्निविष्टं श्रद्धानदी विमलचित्तजलाभिषिक्तं नित्यं समाधिकुसुमेरपुनर्भवाय ज्योतिषान्तं सर्वलोकान्तरस्थम् ओङ्कारारव्यं योगिहृद्यानगम्यं साङ्गं शक्तिं सायुधं भक्तसेव्यं सर्वाकारं विष्णुमावाहयामि। कलपद्रुमे मणिवेदि मध्ये सिंहासने स्वर्णमयं सरतनं विचित्रवस्त्रावृतमच्युत प्रभो गहाणलक्ष्मी धरणी समन्वितम् पादोदकं ते परिकल्पयामि पुण्यं सरितसागरतोयनीतं पाद्यं प्रदास्ये सुमनः समेतं गृहाण लक्ष्मी धरणी समन्विता। ब्रह्मेन्द्र रुद्राग्निमुनीन्द्र सेव्या पादारविन्दामुद सन्निभाङ्गम् अर्ध्यं गृहाणाश्रित पारिजातं श्रिया साम्भोजदलायताक्षं तीर्थोदकं गाङ्गमिदं हि विष्णो त्रिविक्रमानन्तमया निवेदितं दध्याज्ययुक्तं मधुपर्कसंज्ञं गृहाण देवेश यथा क्रमेण। आकल्प संशोभित दिव्यगात्र राकेन्द्रुनीकाशमुखारविन्द दत्तं मया चाचमनं गृहाण श्रीकेशवानन्तधरारिदारिन्। तीर्थोदकः काञ्चन कुम्भसस्थे सुवासितैर्देवं सुमन्त्रपूते मायार्पितं स्नानमिदं गृहाण पादाब्जनिष्ठोतनदी प्रवाह। मन्दाकिनी जहुनुसुतार्य गौतमी वेण्यादितीर्थेषु च पुण्यवत्सु आनीतमम्भो घनसारयुक्तं श्रीखण्डमिश्रं कुसुमादिसंसृतं कामधेनोः देवर्षि पितृतृप्तिदं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यतां। चन्द्रमण्डल सङ्काशं सर्वदेवप्रियं दधि स्नानार्थं ते मया दत्तं प्रीत्यर्थं प्रतिगृह्यताम्। आज्यं सुराणामाहारमाज्यं यज्ञे प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिगृह्यताम्। सर्वौषधि समुत्पन्नं पीयोषममृतं मधु स्नानार्थं ते प्रयच्छामि गृहाण परमेश्वरम्। यक्षुदण्ड समुद्भूत दिव्यशरकारया हरिं स्नपयामि सदा भक्त्या प्रीतो भव सुरेश्वर। स्वर्णाञ्चलं चित्रतरं सुशोभितं कौशेययुग्मं परिकल्पितं मया दामोदर प्रावरणं गृहाण मायाबल प्रावृत दिव्यरूपं सुवर्णतन्तूद्भवयज्ञसूत्रं मुक्ताफलस्योत्तमनेकरत्नं गृहाण तद्वप्रियमुत्तरीयं स्वकर्मसूत्रान्तरिणे नमोऽस्तु। कस्तूरिकाकर्दमचन्दनानि काश्मीरसंयोजितगन्धसारे विलेपनं स्वीकुरु देवदेव श्रीदेवि वक्षोजविलेपनाङ्ग। श्रीगन्धं चन्दनोर्मिश्रं कर्पूरेण सुसंयुतं विलेपनं सुरश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यताम्। सेवन्तिकावकुलचम्पकपाटलाब्जे पुन्नागजातिकरवीररसालपुष्पे बिल्वप्रवाल तुलसीदलमल्लिकाभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। आरामपुष्पाणि मनोहराणि जलाशयस्थानि सुपल्लवानि सुवर्णपुष्पाणि मायार्पितानि त्वं गृह्यतां देववर प्रसीद। केयूरकटके चैव हस्ते चित्राङ्गुलीयकम्। माणिक्योल्लासमुकुटं कुण्डले हारशोभितं नाभौ नायकरत्वं च नूपुरे पादपद्म्योः आङ्गुलिमुद्रिकाश्चैव गृहाण पुरुषोत्तमं श्रीखण्डलाक्ष्यासितकाष्ठादिव्य कर्पूरकाला गुरुकर्दमानी स्वचोरकाचन्दनदेववदारु मानसीनखं शैलपूजितकाश्च काला गुरुप्रचुरगुग्गुलगन्धधूपेर् नानाविधैः सुरभितैः खलु धूप्यमानैः त्वां धूपयामि रघुपुङ्गव वासुदेव लक्ष्मीपते मयि दयां कुरु लोकनाथ। सूर्येन्दुकोटिप्रभवासुदेव दीपावलिं गोधृतवर्तिकायुक्तां गृहाणलोकत्रयपूजिताङ्घ्रे धर्मप्रदीपान् कुरु दीप्यमानं स्वामिन् लक्ष्मीश देवेश भक्तलोकदयानिधे ज्ञानतो वापि भक्त्या शक्त्या समर्पितं मयोपनीतं नैवेद्यं पञ्चभक्ष सुभोजनं मक्षिकामशकाः केशाः पृथुबीजानि वल्कलाः पाषाणमस्थिकं सर्वं कृमिणीकीटपिपीलिकाः एतान् सवान् परित्यज्य शुचिपाकानि यानि वै तानि सर्वाणि गृह्णीष्व मया दत्तानि माधव। कदलीपनसम्राणां सुपक्वानि फलानि च अन्नं चतुर्विधं सूपं सद्यस्तप्तधृतं दधि मया समर्पितं सर्वं सङ्ग्रहाण श्रिया सह। सौवर्णस्थालिमध्ये मणिगणखचिते गोघृताक्तागन सुपक्वान् भक्ष्यान् भोज्याश्च लेह्यान् परिमित महाचोष्यन्नं निधाय नानाशाकैरुपेतं दधि मधु सुगुड क्षीरपानीययुक्तं ताम्बूलं चापि विष्णो प्रतिदिवसमहो मानसे कल्पयामि। सुपोगरवण्डैश्च शुशुभ्रर्णे सुशङ्खचूर्णैर्धनसारमिश्रे मायार्पितं देवदया समुद्र ताम्बूलमेतत् प्रमुददाग्रहाण नीराजनं स्वीकुरु देव देव नीलोत्पलश्रीकर नीरजाक्ष गृहाण देवासुरमौलिरत्न मरीचिनीराजितपादपद्म पुष्पाञ्जलिं स्वीकुरु पुष्कराज प्रसन्नकलपद्रुमपारिजात इन्द्रादिवृन्दारकवन्द्यपाद नमोऽस्तु ते देववर प्रसीद। यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिण प्रदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभव त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहुवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यस्व परमेश्वर। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दनं यत् पूजितं मया देव परिपूर्णं तदस्तु मे। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमीति मां मत्वा क्षमस्व परमेश्वर। मत्समो नास्ति पापिष्ठः त्वत्समो नास्ति पापः इति संचित्य देवेश यथेच्छसि तथा कुरु। भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं मम। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्तिः पुण्याच्च तव दर्शनात्। रूपं देहि जयं देहि यशो देहि द्विषो जहि पुत्रान् देहि धनं देहि सर्वान् कामाश्च देहि मे।